वक्रतुण्डमहाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। शरदा शरदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। ఓం గం గణపతయే నమః, సద్గురవే నమః, శ్రీ మహాసరస్వత్యై నమః. ముందుగా ధ్యానం చేసుకుందామా అమ్మవారిది. శ్రీ విద్యాం పరిపూర్ణమేరుశిఖరే బిందుత్రికోణే స్థితాం వాగీశాది సమస్తభూతజననీం మంచే శివకారకే కామాక్షీం కరుణారసార్ణవమయీం కామేశ్వరాంకస్థితాం కాంతాం చిన్మయకామకోటినిలయాం శ్రీబ్రహ్మవిద్యాం భజే. శ్రీమాత్రే నమః. ఓం నమః శివాయ. ఏకాంబర సహిత కామాక్షీదేవ్యై నమః. మూక పంచశతి మందస్మిత శతకం 46వ శ్లోకం నుంచి 60వ శ్లోకం వరకు చెప్పుకోవడానికి ప్రయత్నం చేద్దామమ్మా. ఓం గం గణపతయే నమః, సద్గురవే నమః, శ్రీమాత్రే నమః, శ్రీ ఏకాంబరేశ్వర సహిత కామాక్షీదేవ్యై నమః. శైత్యప్రక్రమమాశ్రితోऽపి నమతాం జాడ్యప్రధాం ధూనయన్ రాగవ్యంజనపేశలోऽపి గిరిశే వైమల్యముల్లాసయన్ లీలాలాపపురస్సరోऽపి సతతం వాచం యమాన్ ప్రీణయన్ కామాక్షి స్మితరోచిషాం తవ సముల్లాసః కథం వర్ణ్యతే. శ్రోణీ చంచలమేఖలాముఖరితిం లీలాగతం మంధరం భ్రూవల్లీచలనం కటాక్షవలనం మందాక్షవీక్షాచణం యద్వైదగ్ధ్యముఖేన మన్మథరిపుం సమ్మోహయంత్యం జసా శ్రీకామాక్షి తవ స్మితాయ సతతం తస్మై నమః కుర్మహే. శ్రీమాత్రే నమః. శ్రీకామాక్షి మనోజ్ఞమందహసితజ్యోతిః ప్రరోహే తవ స్ఫీతస్వేతిమసార్వభౌమసరణి ప్రాగల్భ్యమభ్యేయుషీ చంద్రోయం యువరాజతాం కలయతే చేటీధురం చంద్రికా గంగా సా చ సుధాఝరీ సహచరీ సాధర్మ్యమాలంబతే. శ్రీమాత్రే నమః. జ్యోత్స్నా కిం తనుతే ఫలం తనుమతామౌష్ట్యప్రశాంతిం వినా త్వన్మందస్మితరోచిషా తనుమతాం కామాక్షిరోచిష్ణునా సంతాపోపి నివార్యతే నవవచః ప్రాచుర్యమంకూర్యతే. सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च संचार्यते। श्रीमात्रे नमः। वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्त्यैव सम्पद्यते। स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्याः स्मितदीधितेर्विसदिमा नैसर्गिको भासते। प्राकाश्यं परमेश्वर प्रणयिनि त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षयाम्। यद्भीत्येव निलीयते हिमकरो मेघोदरे सुक्तिका गर्भे मौक्तिकमण्डली च सरसे मध्ये मृणाली च सा। हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयन् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयेत्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयन् कामाक्षि स्मितमञ्जरी तव कथं कारं मया कथ्यते। श्रीमात्रे नमः। संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमं वाणी पद्धति दूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कथयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरसस्यन्दोमयि स्यन्दताम्। श्रीकामाक्षि महेश्वरे निरुपमप्रेमाङ्कुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन् माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्ध्ना सुरनिम्नगां च कलिकामिन्दोश्च तां निन्दति। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकरा ये वैषद्यदशाविशेषसुभगास्ते मन्दहासाङ्कुराः। कामाक्ष्याः सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी गुम्भनडम्बरे च हृदये कीर्तिप्रेरोहे च मे। श्रीमात्रे नमः। कामाक्ष्या मृदुलस्मितां सुनिकरा दक्षान्तके वीक्षणे मन्दाक्षाग्रहिला हिमद्युतिमयूखाक्षेपदीपाङ्कुराः। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते गङ्गानीव पयांसि देवि पटलान्यल्पस्मितज्योतिषाम् येन पङ्कपरम्परामलिनताम् एकाम्रनाथ प्रिये प्रज्ञानात् सुतरां मदीयदिषणां प्रक्षालयन्तु क्षणात्। अश्रान्तं परतन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णनमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। శ్రీమాత్రే నమః. श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दळति प्रियस्य वदनालोके समाभूषणे श्लेक्ष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे पुल्लति। శ్రీమాత్రే నమః. ఓం నమః శివాయ. किन्त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्धं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्विन्नैकटिकं गिरो मधुरिमाभ्यासाय नव्यं पयः। श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। శ్రీమాత్రే నమః. भूषावक्त्रसरोरुहस्य सहजा वाचां सखी सरस्वती नीवीविभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा। जीवातुर्मदनश्रियस्य शिरुचेरुच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। శ్రీమాత్రే నమః. सूतिः स्वेतिमकं दळस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथोनिधेः। वाटिका च न कौसुमी मधुरिमस्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी। శ్రీమాత్రే నమః. ఏతత్ ఫలం సర్వం సద్గురుచరణారవిందార్పణమస్తు. సద్గురవే నమః. శ్రీమాత్రే నమః. శ్రీ సీతారామలక్ష్మణ భరత శత్రుఘ్న సహిత హనుమతే నమః.